अथ परब्रह्म अष्टोत्तरनामावली। ॐ ॐ सत्याय नमः। ॐ धर्माय नमः। ॐ सच्चिदानन्दाय नमः। ॐ अनन्ताय नमः। ॐ आधाराय नमः। ॐ निर्गुणाय नमः। ॐ गुणेश्वराय नमः। ॐ मायातीताय नमः। ॐ मायाधीशाय नमः। ॐ ब्रह्मणे नमः। ॐ परब्रह्मणे नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ पवित्राय नमः। ॐ योगेश्वराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भवभयहराय नमः। ॐ भवेश्वराय नमः। ॐ ज्ञानस्वरूपाय नमः। ॐ परात्पराय नमः। ॐ आत्मने नमः। ॐ परमात्मने नमः। ॐ श्रीनारायणाय नमः। ॐ श्रीजगन्नाथाय नमः। ॐ श्रीजगदीश्वराय नमः। ॐ श्रीलीलावताराय नमः। ॐ श्रीदिव्यविग्रहाय नमः। ॐ श्रीभक्तवत्सलाय नमः। ॐ श्रीपूर्णकामाय नमः। ॐ श्री अनन्तरूपाय नमः। ॐ श्री सर्वव्यापकाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री परमेश्वराय नमः। ॐ ह्रीं आद्यशक्तये नमः। ॐ ह्रीं आदिमूलायै नमः। ॐ ह्रीं मातृस्वरूपाय नमः। ॐ ह्रीं जगज्जननीरूपायै नमः। ॐ ह्रीं चराचरकारिण्यै नमः। ॐ ह्रीं सृष्टिस्थितिलयकारिण्यै नमः। ॐ ह्रीं करुणामयै नमः। ॐ ह्रीं सर्वजीवतापहारिण्यै नमः। ॐ ह्रीं सर्वजीवपापनाशकारिण्यै नमः। ॐ ह्रीं परमाप्रकृत्यै नमः। ॐ ह्रीं ब्रह्मशक्तिस्वरूपिण्यै नमः। ॐ श्रीशुद्धाय नमः। ॐ श्रीनिर्दोषाय नमः। ॐ श्रीनिरञ्जनाय नमः। ॐ श्री अचलाय नमः। ॐ श्री अक्षराय नमः। ॐ श्री हृताय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री नियामकाय नमः। ॐ श्री चैतन्याय नमः। ॐ श्री हंसाय नमः। ॐ श्री परमहंसाय नमः। ॐ श्री त्यागप्रियाय नमः। ॐ श्री योगमार्गदर्शिणे नमः। ॐ श्री नित्याय नमः। ॐ श्री अन्तर्यामिने नमः। ॐ श्री ध्यानगम्याय नमः। ॐ श्री आत्मस्थाय नमः। ॐ श्री भक्तहृदयवासिने नमः। ॐ श्री निष्कामकर्मप्रेरकाय नमः। ॐ श्री मोक्षकारकाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री परमपुरुषाय नमः। ॐ श्री अवतारिणे नमः। ॐ श्री धर्मसंस्थापकाय नमः। ॐ श्री साधुजनरक्षकाय नमः। ॐ श्री दुर्जननाशकाय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री धर्मस्वरूपाय नमः। ॐ श्री मधुराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री केशवाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री निर्दोषचरिताय नमः। ॐ श्री कामाद्रिवासाय अनादिदोषपरिहाराय नमः। ॐ श्री अभयाय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री ऋषिगणसुपूजिताय नमः। ॐ श्री असुरदलविनाशिने नमः। ॐ श्री राजराजेश्वराय नमः। ॐ श्री विष्णवे नमः। ॐ श्री अजन्मने नमः। ॐ श्री रामाय नमः। ॐ श्री आत्मरामाय नमः। ॐ श्री वरिष्ठाय नमः। ॐ श्री गदाधराय नमः। ॐ श्री वैराग्यस्वरूपाय नमः। ॐ श्री साधकजनप्रियाय नमः। ॐ श्री संशयनाशकाय नमः। ॐ श्री भावमुखस्थिताय नमः। ॐ श्री गुरुजन इष्टाय नमः। ॐ श्री प्रज्ञानदात्रे नमः। ॐ श्री अविनाशिने नमः। ॐ श्री सनातनाय नमः। ॐ श्री रामकृष्णाय नमः। ॐ श्री आनन्दमूर्तये नमः। ॐ श्री आदित्याय नमः। ॐ श्री विश्वरूपाय नमः। ॐ श्री चिद्घनकायाय नमः। ॐ श्री बोधस्वरूपाय नमः। ॐ श्री पूर्णाय नमः। ॐ श्री गुरवे नमः। ॐ श्री सर्वदेवदेवी स्वरूपाय नमः। ॐ श्री भागवत भक्त भगवद्रूपिणे नमो नमः। ॐ शान्तिः शान्तिः शान्तिः। ॐ।